भवेत् रोगात् प्रमुच्यते रोगी बन्धो मुच्येत बन्धनात् श्रियं च लभते नित्यं रिष्टिस्तस्य न जायते यः करे धारय नित्यं तस्यारिष्टि न जायते। पठनात् कवचाशयस्य सर्वपापात् प्रमुच्यते। मृतवत्सा च जनारी काकबन्धा च या भवेत् जीववत्सा पुत्रवती भवत्येव न संशयः। एतां रक्षां पठेत् यस्तु अङ्गं स्पृष्टापि या पठेत्। ॐ जवाकुसुमसङ्काशं कश्यपेयं महादुतिं धन्तारिं सर्वपापघ्नं प्रणहतस्मि दिवाकरम्। ॐ दिव्याशङ्खोतुषराभं क्षीरदारुणभौ सम्भवं नमामि शशिनं भक्त्या सम्मरमुकुटभूषणाम्। ॐ धरणी गर्भसम्भूतं विद्युत्पुञ्जसमप्रभं कुमारं शक्तिहस्तं च लोहिताङ्गं नमामः। ॐ प्रियङ्गोकुलिकाश्यामं रूपेण प्रतिमबुभां सोमं सर्वगुणप्रीतं नमामि शशिनाश्रुताम्। ॐ देवतानां ऋषीणां बन्धभूत।